सभायै नमः। श्रीगुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। केन्द्रीय संस्कृत विश्वविद्यालयेन आयोजिता इयं अन्ताराष्ट्रीय संगोष्ठी प्रचलति। तस्य विश्वविद्यालयस्य अध्यक्षाः कुलपतिमहाशयाः सहृदयाः अस्माकं प्रिय सुहृदः श्रीनिवास वार्खेडी महाशयाः एवं अस्मिन् सदसि उपस्थिताः मया साकम् उपस्थिताः एवं तत्रापि उपस्थिताः महान्तः नाम्ना यदि अहं वदामि तर्हि महान् समयः गतो भवति इति नोच्चार्यते। सर्वेषाम् अभिनन्दनपूर्वक नमस्काराः मया उच्यन्ते। तत्र ये छात्राः सन्ति, शोधछात्राः सन्ति, तेषामपि अभिनन्दनम्। इतोपि सम्यक् शोधकार्यं प्रचलतु इति आशासे। प्रथमतः संगोष्ठी विषये विश्वविद्यालय अधिकारिणः अभिनन्दामि। ईदृशं कार्यं शोधछात्राणाम् अत्यन्तम् उपयोगजनकं भविष्यति इत्यत्र न कोऽपि संशयः। यतः वयं सर्वे छात्रार्थमेव स्मः। यदि ईदृशं कार्यं निरूह्यते तर्हि अत्यन्तं समीचीनं भवति इति तत्र अस्माकं मित्रवर्यान् वार्खेडी महाभागान् अभिनन्दामि। तेषां कृते हृदयपूर्वक कृतज्ञतापूर्वक नमस्कारा अपि मया प्रोच्यन्ते। इदानीं वैज्ञानिकविषये प्रायशः पत्रद्वयं तत्रैव प्रस्तुतं वर्तते। वैज्ञानिकविषये शोधछात्रैः सर्वैरपि यत्नः कर्तव्य एव। परन्तु इदं मनसि स्थापनीयं, प्राचीनपद्धतिः नैव त्यक्तव्या। या साम्प्रदायिकपद्धतिः अस्ति सा नैव त्यक्तव्या। प्राचीनपद्धत्या एवं आधुनिकपद्धत्या यन्त्रारोपणं कथं कर्तुं शक्यते, इतोपि भाषायाः कृते कथं वयं सेवां कुर्मः इति आलोचनम् अवश्यं वक्तव्यमेव। तद् आवश्यकमेव, तेन यत्नेन भवितव्यमेव। परन्तु शास्त्रं गुरुमुखतः सम्यक् यदि पठ्यते, तत्र व्युत्पत्तिः यदि सम्यक् सम्पाद्यते, तदानीमेव एतादृश वैज्ञानिकपद्धतौ भवतां सहयोगः फलप्रदः भवति इति अहं शोधछात्राणां कृते सूचना क्रियते। नूतनपद्धत्या अस्माभिः आलोचनीयं। तत्र अस्माकं व्याकरणशास्त्रे एव बहवः न्यासाः तत्र भट्टोजीदीक्षितमहाभागैः प्रौढमनोरमायां प्रदर्शिताः सन्ति, महाभाष्ये प्रदर्शिताः सन्ति। इदं सूत्रं नावश्यकमिति प्रदर्शितमस्ति। इदं सर्वं
व्युत्पत्तिदायकमिति भवद्भिः मनसि स्थापनीयम्। एवम् आलोचनं कर्तव्यम्। तदानीं किं भवति, इतोपि व्युत्पत्तिः वर्धिता भवति। शास्त्रम् अवश्यम् अध्येतव्यम्। तत्रस्थाः विषयाः सम्यक् ज्ञातव्याः इति प्रथमतः मया एका सूचना छात्राणां कृते कृता वर्तते। अध्यक्षस्थाने अहम् उपवेशितः। तदर्थं भवतां सर्वेषां कृते धन्यवादाः समर्प्यन्ते। केवलं गुरूणाम् अनुग्रहः, अस्माकं गुरवः गोडा सुब्रह्मण्यशास्त्री महाभागाः, चतुश्शास्त्रपण्डिताः, तेषां सकाशे अध्ययनं कृतमित्येव अस्माकं गौरवम्। सुहृदः महान्तः श्रीनिवासवार्खेडे महाभागा अपि जानन्ति। तेपि सम्प्रदायपद्धत्या आगताः, सम्प्रदायपद्धत्या शास्त्रम् अधीतवन्तः, तेपि जानन्ति। तेषां महाभागानाम् अनुग्रहेणेव मम ईदृशं गौरवं लब्धमिति अहं भावयामि। एकः विषयः वक्तव्यः इति मया चिन्तितः। कीदृशः विषयः स्वीकर्तव्यः इति चिन्तनं कृत्वा शोधच्छात्राणाम् आलोचनं यथा वर्धते तथा एवं भवति इति अयं न्यासः कश्चन मया स्वीकृतः, वाचि ह्रस्वश्च इति। इतः आरभ्य 20 निमेषकाले अहम् अवश्यं समापयामि। 15 अथवा 20, तदपेक्षया अधिकः समयः नैव स्वीक्रियते। इदं पश्यन्तु, ङितिह्रस्वश्च वामि इति सूत्रद्वयं वर्तते। ङितिह्रस्वश्च इति सूत्रे योगद्वयम् अस्ति। ङिति इति योगः, ह्रस्वश्च इति अपरः योगः। समीचीनं। तत्र अनुवृत्त्यादिकं सर्वम् अस्ति। केवलम् अर्थः उच्यते योगद्वयस्य। इयङ् उवङ् स्थानौ स्त्रीशब्दभिन्नौ नित्यस्त्रीलिङ्गौ दीर्घौ ईदूतौ वा नदीसंज्ञौ स्तः ङित्सु। ङित् प्रत्ययेषु ङित्संज्ञक प्रत्ययेषु परेषु। समीचीनं। चत्वारः प्रत्ययाः सन्ति। ङि, ङसि, ङस्, ङि। एतेषु चतुर्षु प्रत्ययेषु परतः दीर्घ एतादृश दीर्घ ईकार ऊकाराणां वा नदीसंज्ञा विकल्पेन नदीसंज्ञा भवति। ईकार ऊकाराणाम् इति बहुवचनं कथमित्युक्तौ प्रयोगस्थ ईकार ऊकारौ स्वीकृत्य भवति। उदाहरणं श्रियै, श्रिये। समीचीनं। श्री शब्दः, ङे प्रत्ययः, श्री ए इति स्थिते अयं नित्यस्त्रीलिङ्गः। एवम् अत्रस्थः ईकारः इयङ् स्थानः। एवं स्त्री शब्द भिन्नः विकल्पेन नदीसंज्ञा भवति। समीचीनं। नदीसंज्ञायाम् आण्णद्याः आडागमः, आटश्चेति वृद्धिः। श्री ऐ इयङ्गादेशः, अयं वस्तुतः धातुः। अतः अचिस्नु धातुभ्रुवां युवोर्यङ् उवङ्गौ इति सूत्रेण यङ्गादेशः श्रीयै। यदि नदीसंज्ञा न भवति तदानीं तूष्णीं यङ्गादेशः श्रिये। समीचीनम्।
ङिति इति प्रथमयोगस्य अर्थः उदाहरणं च मया उक्तं। ह्रस्वश्च इति द्वितीयः योगः। केवलम् अयमेव भेदः सूत्रद्वयस्य योगद्वयस्य। प्रथमयोगे नित्यस्त्रीलिङ्गौ स्त्रियाख्यौ इति पदम् अनुवृत्तं। नित्यस्त्रीलिङ्गौ इति, अत्र तूष्णीं स्त्रीलिङ्गौ इति। नित्यस्त्रीलिङ्गत्वेन आवश्यकता नास्ति, व्याख्यानात् आवश्यकता अपि अस्ति। इयङुवङ् स्थानौ स्त्रीशब्दभिन्नौ स्त्रीलिङ्गौ इदुतौ ह्रस्वौ इकारोकारौ वा नदीसंज्ञौ स्तः। समीचीनं। मतिशब्दः यदि नदीसंज्ञा अस्ति मत्यै, यदि नदीसंज्ञा नास्ति घिसंज्ञा अस्ति इति कृत्वा मतये, घेर्ङिति इति गुणः मतये। समीचीनम्। अत्र नित्यस्त्रीत्वं नावश्यकं न स्वीकर्तव्यमिति उक्तं किल, तत्र व्याख्यानात् इत्युक्तम् इषु शब्दः, अशनि शब्दः, उभयलिङ्गः, एवम् अन्ये पट्वादि शब्दाः त्रिलिङ्गाः, तेषां संग्रहणार्थं नित्यस्त्रीलिङ्गौ इति नोक्तम्। सूत्रद्वयं ङिति ह्रस्वश्च इत्यत्र योगविभागः कृतः, अर्थः मया उक्तः, उदाहरणम् अपि उक्तम्। द्वितीयं सूत्रं किमस्ति? वामि। पुनः इयङुवङ् स्थानौ स्त्रीशब्दभिन्नौ नित्यस्त्रीलिङ्गौ ईकारोकारौ आमि वा नदीसंज्ञौ स्तः। इतः प्राक् ङित्सु नदीसंज्ञा विहिता। समीचीनम्। इदानीम् आमि नदीसंज्ञा विहिता। श्रियाम्, श्रीणाम्। स्त्रीशब्दः षष्ठी बहुवचने आमि। यदि नदीसंज्ञा अस्ति ङिति ह्रस्वश्च इति सूत्रेण तु न प्रवर्तते। ङित् परकत्वाभावात्, ङित् प्रत्ययपरकत्वाभावात् वामीति सूत्रेण विकल्पेन नदीसंज्ञा जाता। यदि नदीसंज्ञा अस्ति ह्रस्वनद्यापोनुटु इति नुडागमः, श्रीणामिति रूपम्। यदि नदीसंज्ञा नास्ति तूष्णीम् इयङ् आदेशः कर्तव्यः, श्रियाम् इति रूपम्। समीचीनम्। इदानीम् एतस्य सूत्रद्वयस्य स्थाने एकः योगः क्रियते, वाचि ह्रस्वश्च इति न्यासः। सूत्रद्वयं मास्तु। इदानीं वैज्ञानिकपद्धत्या इत्युच्यते किल, आलोचनम् आवश्यकमिति छात्राणां कृते मया वारं वारम् उच्यते। आलोचनीयं भवद्भिः। इदानीं वाचि ह्रस्वश्च इति न्यासः मया उच्यते। अस्य न्यासस्य इदम् एकं क्रोडपत्रमिति भावयन्तु। अस्य न्यासस्य उपरि भवद्भिः दोषाः वक्तव्याः, मया समाधानानि वक्तव्यानि। तदानीं किं भवति? क्रोडपत्रं वर्धते। तदावश्यकं। भवद्भिः प्रश्नः कृतः इति मम किं दुःखं नास्ति, भीतिरपि नास्ति। कुतः न ज्ञायते चेत् पृच्छामि। महान्तः सन्ति अत्र अस्मिन् सदसि, अहं जानामि ते महान्तः वाराणसीस्थाः। एवञ्च तत्र आलोचनम् आवश्यकं। पश्यन्तु, वाचि ह्रस्वश्च इति मया न्यासः क्रियते। मया इत्युक्तौ वस्तुतः मया न, अस्माकम् आन्ध्रदेशे महन्तः चिलुकूरिचतुष्टयमिति शतसंवत्सरेभ्यः प्राक् महान्तः आसन्। चिलुकूरिचतुष्टयमिति चत्वारः सोदराः, तैः निर्मितानि बहूनि क्रोडपत्राणि। इदानीं तत्र के विषयाः सन्ति इति इदानीम् अस्माभिः किम् आलोचनं क्रियते। पश्यन्तु, वाचि ह्रस्वश्च इति न्यासः, पुनः योगविभागः क्रियते। वाचि इति योगः, ह्रस्वश्च इति अपरः योगः। अयमेव विशेषः ङित्सु इति नास्ति। इदानीं ङित्सु इति स्थाने अचि इत्यस्ति। समीचीनम्। पुनः सूत्रस्य अर्थः, वाचि इत्यस्य इयङुवङ् स्थानौ स्त्रीशब्दभिन्नौ नित्यस्त्रीलिङ्गौ अचि ईकारोकारौ दीर्घौ
अचि वा नदी संज्ञौ स्तः अचि ह्रस्वश्च पुनः इयङौवङ स्थानौ स्त्री शब्द भिन्नौ स्त्रीलिंगौ वा नदी संज्ञौ स्तः अचि समीचीनं सूत्रद्वयस्य अर्थः वाची इति प्रथमसूत्रस्य एकः अर्थः ह्रस्वश्च इति द्वितीययोगस्य अर्थः उभयत्रापि ङित्सु इति नास्ति अचि इत्येव अस्ति इदम् इदानीं श्रियै श्रिये इति रूपद्वयं सिद्धं भवति प्रथमयोगेन समीचीनं स्पर्कत्वात् ङित् प्रत्ययाः चत्वारः सर्वे अपि अजादि प्रत्ययाः ङे ङसि ङस् ङि इति अच्परकत्वम् अस्ति विकल्पेन नदी संज्ञा क्रियते नदी संज्ञायां श्रियै नदी संज्ञायाः अभावे श्रिये समीचीनम् एवं द्वितीययोगस्य ह्रस्व विषये विधानं कृतं किल मत्यै मतये इत्यादीनि चत्वारि रूपाणि सिद्धानि भवन्ति मति ङे तत्र ह्रस्वः अस्ति विकल्पेन नदी संज्ञायां मत्यै नदी संज्ञायाः अभावे घि संज्ञायां मतये इति एतानि रूपाणि भवन्ति आमि श्रियां श्रीणां रूपद्वयमपि सिद्धं भवति अच्परकत्वात् श्री आम् इति स्थिते अच्परकत्वात् आमि इति नास्ति इदानीम् अचि इत्येव अस्ति अच्परकत्वात् विकल्पेन नदी संज्ञा नदी संज्ञायां नुडागमः श्रीणां नदी संज्ञायाः अभावे श्रियां समीचीनम् इदानीं सम्यक् अस्ति इदानीं क्लेशाः उत्पन्नाः भवन्ति इदानीं मति शब्द विषयेपि विकल्पेन नदी संज्ञा प्रवृत्ता भवति किल इति भवतु मति आम् इति अस्ति अच्परकत्वात् विकल्पेन नदी संज्ञा भवति भवतु नदी संज्ञा पक्षे नद्यन्तत्वात् नुडागमः नदी संज्ञायाः अभावे ह्रस्वान्तत्वात् नुडागमः ह्रस्वनद्यापो नुटिति एवञ्च रूपं सिद्धं मतीनाम् इति रूपं यदिष्टं रूपं सिद्धमेव अन्यः मनसि भवद्भिः आलोचनीयः वोस् प्रत्ययः अस्ति किल इति भवद्भिः वक्तव्यम् ओस् इति शिष्टः अपरः अजादि प्रत्ययः अस्ति भवतु नदी संज्ञा श्री ओस् इति नदी संज्ञायां सत्यामपि अस्माकं क्लेशः नास्ति नदी संज्ञा प्रयुक्त कार्यं किमपि नास्ति श्रियोः इति रूपं भवति मत्योः इति रूपं भवति को दोषः इदानीं वाचिह्रस्वश्च ङितिह्रस्वश्च वामि इति सूत्रद्वयस्थाने ङितिह्रस्वश्च वामि इति सूत्रद्वयस्थाने वाचिह्रस्वश्च इति एकः योगः कर्तुं शक्यते किल इति एकः पूर्वपक्षः करोडपत्रे अस्ति इदानीं मया अयं विषयः ये व्याकरणछात्राः सन्ति तेषां कृते मया दत्तः इदानीं वर्धनीयं करोडपत्रं नाम वर्धनीयम् एकः न्यासः बेस् मया दत्तं इदानीं भवनं भवद्भिः निर्मातव्यम् देव शास्त्रव्युत्पत्तिः शास्त्रविज्ञानं तत् आधुनिकविज्ञानं वा भवतु प्राचीनविज्ञानं वा भवतु इदं भवद्भिः इदम् आलोचनीयं शोधच्छात्रैः अवश्यं मनसि स्थापनीयमिति मया उच्यते इदानीं कश्चन दोषः अस्मिन् न्यासे कश्चन दोषः मया उच्यते भवन्तोपि आलोचयन्तु यदि नूतनाः विषयाः आलोच्यन्ते चेत् मया तत्र योज्यन्ते इदानीं किमस्ति अचिपरे इत्युक्तम् एकः दोषः अस्ति श्रीशब्दात् आमिपरे इदानीं नदी संज्ञायां किं निमित्तम् अच् वर्णः
निमित्तम् एवञ्च अचं निमित्तीकृत्य जाता नदी संज्ञा अजानन्तर्य विघातकं नुडागमं प्रति कथं निमित्तं भवति इति प्रश्नः। सन्निपात परिभाषा विरोधः भवति। सन्निपात लक्षणो विधिर निमित्तं तद्विघातस्य इति। अयि भोः वाम् इति सूत्र करणे अयं दोषः नागच्छति वा इति भवन्तः प्रष्टुं शक्नुवन्ति। एवं किल आमिपरे विहिता नदी संज्ञा विघातकस्य नुडागमस्य कथं निमित्तं भवति इति भवन्तः प्रष्टुम् अर्हन्ति। परन्तु वामी इति सूत्रारंभ सामर्थ्यात् अन्यथा सूत्रमेव अर्थं भवति। यदि सन्निपात परिभाषा तत्र लगति तर्हि सूत्रमेव वामी इति सूत्रमेव अर्थं भवति। सूत्रारंभ सामर्थ्यात् सन्निपात परिभाषा बाध्यते इति वक्तुं शक्यते। भोः परिभाषायाः अनित्यत्वम् इदं भवद्भिः मनसि स्थापनीयं कृपया। यत्र अन्यादृशी गतिः नास्ति तत्र अनित्यत्व पर्यन्तम् अस्माभिः गन्तव्यम्। अन्यथा किं भवति, छात्राः यं कमपि प्रश्नं वयं पृच्छामः, सर् अनित्यत्वादिति ते वदन्ति, सर् अनित्यत्वादिति ते वदन्ति, अनित्या इयं परिभाषा सर् इति वदन्ति। तेषाम् आलोचनाय अस्माभिः किं एकं समयः दातव्यः। अत्र पश्यन्तु, सन्निपात परिभाषा विरोधः अस्ति किल। श्री आम् इति स्थिते इदानीं वाजिह्रस्वश्च इति सूत्रारम्भ सामर्थ्यात् इति नैव वक्तुं शक्यते। ङित्स् चरितार्थम् इदं सूत्रम्। अतः वाजिह्रस्वश्च इति न्यासः कथं कर्तुं शक्यते इति एकः प्रश्नः। प्रश्नस्य समाधानम् अहं वदामि। वा आ अचि इति पदच्छेदः क्रियते। तत्र आ अचि आकारे परे अचि च परे विकल्पेन नदी संज्ञा भवति इति इदानीं तत्र अर्थः विव्रियते। आकारोऽपि अच अचा इत्यनेनैव आकारे परे अपि नाम आमि परे अपि नदी संज्ञायां सिद्धायां पुनः आकारे परे नदी संज्ञा विधानं व्यर्थं सत् सन्निपात परिभाषायाः अत्र अप्रवृत्तिं ज्ञापयति इति वदामः। अन्यथा आकारे परे नदी संज्ञा विधानं व्यर्थं किल। अतः विधान अत्रापि इदानीं पश्यन्तु, अस्माकं ते सर्वे पूर्वपण्डिताः वृद्धाः ऋषितुल्याः ते सर्वे कथम् आलोचनं कुर्वन्ति इति भवन्तः पश्यन्तु। वा आ अचि इति पदच्छेदः क्रियते, अतः ममापि सूत्रारम्भ सामर्थ्यं वक्तुं शक्यते इति समाधानमस्ति जातम्। अन्यः एकः दोषः तं उक्त्वा विरमामि। मत्याशे इति रूपमस्ति। मतिश्च आशा च कथं भवति? इतरेतरयोगद्वन्द्वः। मतिशब्दस्य अनयोः शब्दयोः मध्ये कः शब्दः पूर्वं प्रयोक्तव्यः? किं द्वन्द्वे घी घिसंज्ञाकशब्दः प्रथमं प्रयोक्तव्यः। मतिशब्दस्य घिसंज्ञा अस्ति किल शेषो घ्यसखि इति सूत्रेण, अतः सः शब्दः पूर्वं प्रयोक्तव्यः। एवञ्च मत्याशे इति रूपं भवति इति। इदानीं मति आशा इत्यत्र अच् परः अस्ति। आशा शब्दे आकारः अच् परः अस्ति। एवञ्च वाचिह्रस्वश्च इति भवतां न्यासे प्रवर्तते। यदि नदी संज्ञा प्रवर्तते तदानीं घिसंज्ञा न प्रवर्तते। एकसंज्ञाधिकारात् तत्र नदी संज्ञायां घिसंज्ञा नास्ति। मतिशब्दस्य कथं पूर्वनिपातः भवति इति प्रश्नः वरीवर्ति। तदानीं किं भवेत्? एकवारं मतिशब्दस्य अनन्तरम् आशाशब्दस्य वा पूर्वं प्रयोक्तव्यः प्रयोगः वा स्यात्। मतिशब्दस्य पूर्वं प्रयोगः कथं स्यात् इति एकः प्रश्नः अस्मिन् न्यासे अस्ति।
ङितिरस्वश्च वामीति न्यासे तु अयं प्रश्नः नास्ति। ङित्सु विधानात्, आमि विधानात् अत्र ङित् ङित् प्रत्ययाः न सन्ति, आम् प्रत्ययः नास्ति, अतः तस्मिन् न्यासे अयं प्रश्नः नास्ति। अस्मिन् न्यासे नूतन न्यासे अयं प्रश्नः अस्ति इति। तत्र एवं समाधानमस्ति। अयि भोः, सूत्रं किमस्ति? नेयङ् स्थानावस्त्री सूत्रे इति सूत्रात् इयङ् स्थानौ इति पदम् अनुवृत्तमत्र। इयङ् स्थानौ ईकारोकारौ अथवा इकारोकारौ नदीसंज्ञौ स्तः। कथम् इयङ् प्रत्ययोः योग्यता कथं लभ्यते? प्रत्यये परे एव। अचिष्णु धातु भ्रुवां योर् इयङ् सूत्रेण प्रत्यये परे, अजादि प्रत्यये परे एव किल इयङ् विहितौ। एवञ्च इयङ् स्थानौ इत्युक्तत्वात् अचि इत्यनेन अजादि प्रत्यये परे इत्यर्थः अस्माभिः कल्प्यते। आशा शब्दः प्रत्ययः नास्ति, अतः प्रत्ययपरकत्वाभावात् अत्र नदीसंज्ञा न प्रवर्तते, अतः दोषः नास्ति। एवञ्च ङितिरस्वश्च वामी इति सूत्रद्वयस्थाने वाचिह्रस्वश्च इति एकं सूत्रं कर्तुं शक्यते किल इति एकः न्यासः भवतां पुरतः प्रतिपादितः वर्तते। एवमेव वक्तव्यम् इति भाति। वस्तुतः एवं कथने दोषाः सन्ति वा इति एतावत्पर्यन्तं प्रतिभाने नागताः। भवतु, व्युत्पादनार्थमेव छन्दोवत् सूत्राणि भवन्ति, सूत्रप्रत्याख्यानमस्ति, सर्वथा नावश्यकमिति वा अर्थः? विपरिणामः क्रियते, सर्वथा तथैव कर्तव्यम् इति वा नियमः? छन्दोवत् सूत्राणि भवन्ति। सूत्राणां पारायणे यत् फलं तादृश यथा सूत्राणि यया अनुपूर्व्या सूत्राणि सन्ति तया अनुपूर्व्या तादृशसूत्राणां पारायणे एव पुण्यं फलं लभ्यते। अतः चिन्ता नास्ति। इदं सर्वं व्युत्पादनार्थमेव, शास्त्रव्युत्पादनार्थमेव इदं सर्वम्। इतः प्राक् नागेशादि महापण्डितैरपि एवं विचारः कृतः, अस्माभिरपि एवं विचारः कर्तुं शक्यते। एवं विचारकरणेन भवताम् अवश्यं किं भवतां शोधविषये महत् प्रयोजनं लभ्यते इति अहं भावयामि। पुनरेकवारम् अत्र छात्राणां परिसरः इति मया ज्ञातं, भवतः सर्वान् अभिनन्दामि। भवद्भिः यत् शोधकार्यं क्रियते तेन शोधकार्येण आगामि छात्राणां प्रयोजनम् अवश्यं यथा लभ्यते तत् मनसि स्थापनीयं। तूष्णीं नैव लेखनीयं। कुतः मया उच्यते इत्युक्तौ मया मनसि क्लेशः जायते। कांश्चन शोधप्रबन्धान् दृष्ट्वा तत्र मनसि स्थापनीयम्। आगामि छात्राणां मार्गदर्शनं भवद्भिरेव कर्तव्यं भवति। भवन्तः सर्वे अग्रेसरा भवन्तु इति मया आशासा क्रियते। पुनरेकवारं सर्वेषां प्रत्येकशः अस्माकं पूज्यस्थाने वर्तमानाः यद्यपि सुहृद्वराः महान्तः विशिष्टाः पंडिताः आचार्य श्रीनिवास वार्खेडे महाभागाः तान् विदुषः एवं भवतः सर्वान् अभिनन्द्य अत्र मया समाप्तिः क्रियते। प्रणामः।